मधुसूदनं मङ्गलं पुण्डरीकाख्यो मङ्गलं गरुडध्वज ॐ विष्णुरूपाय तेस्तैव वैवाह कर्म मे भव। इन बस यहाँ बस। अब आगे मैंने बेग बस हात हात। अपवित्रं पवित्रं दस्पां गतं गतं विभो दस्परे पुण्डरीकाक्षं स्तमेऽहं परमेश्वरीमति तमेऽहं परमेश्वतिः। ओं वटुमन्त्रस्य ब्रह्मारुषि गायत्री छन्द वटुर्देवता ग्रहणे विनियोग। ॐ ह्रीं क्लीं श्रीं पटुकाय नमो नमः। अतसि कुसुमं श्यामं पद्माख्यं तदवासकं कदम्बमालिनीं कृष्णं ध्यायत्पन्नास्ति दुर्गति तं भास्करा सोम तमोरुद्रतं प्रजापति तमेव परमात्मानां। दे बेटा वटुमन्त्रमिति श्रुतः सर्वमाङ्गल्यमाङ्गल्यं वरण्ये वरदाद्भव नारायण नमस्कृत्यं सर्वकर्माणि कारयेत्। अभिप्रेत्वाद सिद्धार्थे तेजसुरासुर सर्वविघ्नं विनाशाय। दे बेटा गुणाधिपतये नमः। ॐ वरुणस्य स्तम्भनमसि वरुणस्य स्तम्भ सतनमसि वरुणस्य ऋतुसनमासि। ॐ वरुणाय नमः, इन्द्राय नमः। अस्य इन्द्राय चतुर्दन्ताय वज्रपाणि पुरन्दर प्रातिपदेव नानालङ्कार भूषित इन्द्राय। दे बेटा इन्द्राय आसनं नमः। ॐ ग्रामदेवताय नमः। स्थानेस्पर नमस्तुभ्यं सर्वसौख्यप्रदायिनि सर्वकामं प्रदे देवी सदा मङ्गल्यकारिणि सर्वमाङ्गल्य माङ्गल्ये शिवे सर्वार्थ साधिके शरण्यं त्र्यम्बिके गौरी नारायणी नमस्तुते। इष्टदेवता श्री बिन्दवासिनी देव्याः। दे बेटा आसनं नमः। आसनं दे पूजापूर्वक सिद्धिरस्तु। पाँच बेटा 5 ओम गं गणपतये अर्घ्यं स्वाहा, वरुणाय अर्घ्यं स्वाहा, इंद्राय अर्घ्यं स्वाहा, रामदेवताय अर्घ्यं स्वाहा। अर्घ्यं पूजापूर्वक सिद्धिरस्तु। ওটা হাঁটা হচ্ছে। भिन्न भिन्न कर्तव्यं पञ्चदेवनमो तस्य सिन्दूरेण पूजापूर्वकं स्पदारस्तु। ॐ कलशस्य मुखे ब्रह्मा कण्ठे विष्णुं प्रकर्तिता ओधश्चैव सिद्ध ब्रह्मा मध्यमातृगणं सुता कुख्यतु सागर सप्त सप्तदीपा वसुन्धरा ऋग्वेदश्चं चतुर्वेदम् अथर्वेद नमाम्यहम्। अङ्गष्टं सहिता सर्वा कलशे समर्पिता अत्र गायत्री सावित्री शान्ति पुष्टि करि तथा अयन्तु मम यजमानस्य दुरितक्षयकारिका देवदानव संवादे मध्यमानव महोदधि प्रस्थित स्थिता कुम्भ विष्णूनां विष्णूनां स्वयं तं तीर्थे सर्वदेवाय तन्मूले सर्वदेवता तस्य पूजा पुरस्वामी कलश आवाहित पञ्चदेवता तोडे बेटा कलशले तस्य आसनं च पुष्पायं समर्पयामि। नमस्कार नमस्कार नमो नमः। तस्यं पूजापूर्वकं सिद्धिमामस्तु। अस्यं धूपं स्वाहा दीपं स्वाहा धूपदीपान्ते पूजापूर्वकं पदारस्तु। तस्य पञ्चदेवताभ्याम् अस्यं धूपम देखे बेटा। पञ्चदेवाय ते नमः। गणे नारायण रुद्रे अम्बिके भास्करे तथा भिन्न भिन्न न कर्तव्यं पञ्चदेव नमो नमः। सकलस आवाहित पञ्चदेवताभ्यो एषं धूपं स्वाहा धूपान्ते अमृत नैवेद्यं स्वाहा अमृत नैवेद्यं ते पूजापूर्वकं स्पदाहारस्तु। ओं श्री विष्णु दिया बेटा। ओं श्री विष्णु ओं श्री विष्णु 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 शुक्लांबरं धरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्यायेत् सर्वविघ्न प्रशान्ते स्पते सकल कल्याणं भानुमं यत्र यायति पुरुषस्तमजं नित्यं व्रजामि शरणं हरि संकटक्रगदापाणि द्वारका निलयाश्रित गोविन्द पुण्डरीकाख्यं रक्ष मां शरणं गतयं। जम्बूद्वीपे भारतवर्षे उत्कलप्रदेशे मोदधि उत्तरे महानदी तीरे रामपुर ग्राम सन्निधे अमामुण्डा मध्ये अस्य मम यजमानस्य कार्य तस्य झरणानाम्निः कन्याय अद्य वाग्दान पूजा आगतस्य पूजा कर्माणि कर्म शान्ति अर्थे इष्टदेवता श्री विन्ध्यवासिनी सकल कर्माणि कर्म शुभ अर्थे तस्य शुभ संकल्प। एबे तले तीन थर पकाइ। शुभं भवतु। तीन थर तले पकाइ। शुभं भवतु शुभं भवतु शुभानि भवतु। तस्य पूजा कर्मण्यं सिद्धिमामस्तु सर्वकर्मस्य शान्ति भवतु। अस्य सुमङ्गल्यं करश्चैव लग्नपूजा यते भव श्रीविन्ध्यवासिनी नमस्तुभ्यं मम यजमानस्य मङ्गल इष्टदेवी नम।